वन्दे वन्द्यं सदानन्दं वासुदेवं निरञ्जनम् इन्दिरापतिमाद्यादि वरदेशवरप्रदम्. Students of Vasudeva Kriya Yoga have learned to memorize the 15th chapter of Bhagavad Gita, which is also called as Purushottama Yoga. Purushottama Yoga, this chapter is called as Sarva Shastra Sara. Come, everyone, join in learning this 15th chapter of Bhagavad Gita, which is considered as the summary chapter of Bhagavad Gita, summary chapter of entire gamut of Vedic knowledge. Atha Panchadashodhyayah. Shri Bhagavanuvacha Urdhvamoolamadash-shakham Ashwatham Prahuravyayam Chandamsi yasya parnani Yastam Veda Savedavit. Shri Bhagavanuvacha Urdhvamoolamadash-shakham Ashwatham Prahuravyayam Chandamsi yasya parnani Yastam Veda Savedavit. अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृत्ता विषयप्रवालाः अधश्च मूलानि अनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके. रूपमस्येह ततोपलभ्यते नान्तो न चातिर्न च सम्प्रतिष्ठा अश्रद्धयेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यथा प्रवृत्ति प्रसृता पुराणी. निर्माणमोह वितसङ्गदोष अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वे विमुक्ताः सुखदुःखसज्ञैः गच्छन्त्यमूढा पदमव्ययं तथा. न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा नानिवर्तन्ते तद्धाम परमं मम. ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति. शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात्. श्रोत्रं चक्षुः स्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते. उत्क्रामन्तं स्थितं वापि पुञ्जानं वा गुणान्वितं विमूढान्यानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः. उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः. यतन्तो योगिनश्चैनम् पश्यन्त्यात्मन्यवस्थितम् यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः. यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितम् यतन्तोऽप्य अकृतात्मानो
नैनं पश्यन्त्यचेतसः यदद्वितीयगतं तेजो जगद्भासयते अखिलं यचन्द्रमसि यच्चग्नौ तत्तेजो विद्धि मामकम् यदादित्यगतं तेजो जगद्भासयते अखिलं यच्चन्द्रमसि यच्छाग्नौ तत्तेजो विद्धि मामकम् गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामिश्चौषधी सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्ता पचामि अन्नं चतुर्विधम् अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राण अपान समायुक्ता पचामि अन्नं चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृत् वेदविदेव चाहम् स्वामिमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमपुरुषस्तु अन्यः परमात्मेत्युदाहृतः यो लोकत्रय आविश्य बिभर्त्यव्यय ईश्वर यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यस्माक्षरमितितोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेव असम्मूढो जानाति पुरुषोत्तमां स सर्वविद् मां सर्वभावेन भारत यो मामेव असम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यस्य भारत। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम 15 अध्यायः।